श्रीकृष्णपरब्रह्मणे नमः। ॐ श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता सप्तमोऽध्यायः। सप्तमोऽध्यायः। ज्ञानविज्ञानयोगः। ज्ञानविज्ञानयोगः। श्रीभगवानुवाच। श्रीभगवानुवाच। मय्यासक्तमनाः पार्थ। मय्यासक्तमनाः पार्थ। योगं युञ्जन्मदाश्रयः। योगं युञ्जन्मदाश्रयः। असंशयं समग्रं माम्। असंशयं समग्रं माम्। यथा ज्ञास्यसि तच्छृणु। यथा ज्ञास्यसि तच्छृणु। मय्यासक्तमनाः पार्थ योगं युञ्जन्मदाश्रयः। मय्यासक्तमनाः पार्थ योगं युञ्जन्मदाश्रयः। असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। मय्यासक्तमनाः पार्थ योगं युञ्जन्मदाश्रयः। असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। मय्यासक्तमनाः पार्थ योगं युञ्जन्मदाश्रयः। असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेऽहं सविज्ञानम्। ज्ञानं तेऽहं सविज्ञानम्। इदं वक्ष्याम्यशेषतः। इदं वक्ष्याम्यशेषतः। यज्ञात्वा नेह भूयोऽन्यत्। यज्ञात्वा नेह भूयोऽन्यत्। ज्ञातव्यमवशिष्यते। ज्ञातव्यमवशिष्यते। ज्ञानं तेऽहं सविज्ञानमिदं वक्ष्याम्यशेषतः। ज्ञानं तेऽहं सविज्ञानमिदं वक्ष्याम्यशेषतः। यज्ञात्वा नेह भूयोऽन्यज्ञातव्यमवशिष्यते। यज्ञात्वा नेह भूयोऽन्यज्ञातव्यमवशिष्यते। ज्ञानं तेऽहं सविज्ञानमिदं वक्ष्याम्यशेषतः। यज्ञात्वा नेह भूयोऽन्यज्ञातव्यमवशिष्यते। ज्ञानं तेऽहं सविज्ञानमिदं वक्ष्याम्यशेषतः। यज्ञात्वा नेह भूयोऽन्यज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु। मनुष्याणां सहस्रेषु। कश्चिद्यतति सिद्धये। कश्चिद्यतति सिद्धये। यततामपि सिद्धानां। यततामपि सिद्धानां। कश्चिन्मां वेत्ति तत्त्वतः। कश्चिन्मां वेत्ति तत्त्वतः। मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये। मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये। यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये। यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये। यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः। भूमिरापो नलो वायुः। खं मनो बुद्धिरेव च। खं मनो बुद्धिरेव च। अहङ्कार इतीयं मे। अहङ्कार इतीयं मे। भिन्ना प्रकृतिरष्टधा। भिन्ना प्रकृतिरष्टधा। भूमिरापो नलो वायुः खं मनो बुद्धिरेव च। भूमिरापो नलो वायुः खं मनो बुद्धिरेव च। अहङ्कार इतीयं मे भिन्ना प्रकृतिरष्टधा। अहङ्कार इतीयं मे भिन्ना प्रकृतिरष्टधा। भूमिरापो नलो वायुः खं मनो बुद्धिरेव च। अहङ्कार इतीयं मे भिन्ना प्रकृतिरष्टधा। भूमिरापो नलो वायुः खं मनो बुद्धिरेव च। अहङ्कार इतीयं मे भिन्ना प्रकृतिरष्टधा। अपरेयमितस्त्वन्याम्। अपरेयमितस्त्वन्याम्। प्रकृतिं विद्धि मे पराम्। प्रकृतिं विद्धि मे पराम्। जीवभूतां महाबाहो। जीवभूतां महाबाहो। ययेदं धार्यते जगत्। ययेदं धार्यते जगत्। अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे पराम्। अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे पराम्। जीवभूतां महाबाहो ययेदं धार्यते जगत्। जीवभूतां महाबाहो ययेदं धार्यते जगत्। अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे पराम्। जीवभूतां महाबाहो ययेदं धार्यते जगत्। अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे पराम्। जीवभूतां महाबाहो ययेदं धार्यते जगत्। एतद्योनीनि भूतानि। एतद्योनीनि भूतानि। सर्वाणीत्युपधारय। सर्वाणीत्युपधारय। अहं कृत्स्नस्य जगतः। अहं कृत्स्नस्य जगतः। प्रभवः प्रलयस्तथा। प्रभवः प्रलयस्तथा। एतद्योनीनि भूतानि सर्वाणीत्युपधारय। एतद्योनीनि भूतानि सर्वाणीत्युपधारय। अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा। अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा। एतद्योनीनि भूतानि सर्वाणीत्युपधारय। अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा। एतद्योनीनि भूतानि सर्वाणीत्युपधारय। अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा। मत्तः परतरं नान्यत्। मत्तः परतरं नान्यत्। किञ्चिदस्ति धनञ्जय। किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतम्। मयि सर्वमिदं प्रोतम्। सूत्रे मणिगणा इव। सूत्रे मणिगणा इव। मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। रसोऽहमप्सु कौन्तेय। रसोऽहमप्सु कौन्तेय। प्रभास्मि शशिसूर्ययोः। प्रभास्मि शशिसूर्ययोः। प्रणवः सर्ववेदेषु। प्रणवः सर्ववेदेषु। शब्दः खे पौरुषं नृप। शब्दः खे पौरुषं नृप। रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः। रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः। प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृप। प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृप। रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः। प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृप। रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः। प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृप। पुण्यो गन्धः पृथिव्यां च। पुण्यो गन्धः पृथिव्यां च। तेजश्चास्मि विभावसौ। तेजश्चास्मि विभावसौ। जीवनं सर्वभूतेषु। जीवनं सर्वभूतेषु। तपश्चास्मि तपस्विषु। तपश्चास्मि तपस्विषु। पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ। पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ। जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ। जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ। जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां। बीजं मां सर्वभूतानां। विद्धि पार्थ सनातनम्। विद्धि पार्थ सनातनम्। बुद्धिर्बुद्धिमतामस्मि। बुद्धिर्बुद्धिमतामस्मि। तेजस्तेजस्विनामहम्। तेजस्तेजस्विनामहम्। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनम्। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनम्। बुद्धिर्बुद्धिर्मतामस्मि तेजस्तेजस्विनामहम्। बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम्। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनम्। बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम्। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनम्। बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम्। बलं बलवतां चाहम्। बलं बलवतां चाहम्। कामरागविवर्जितम्। कामरागविवर्जितम्। धर्माविरुद्धो भूतेषु। धर्माविरुद्धो भूतेषु। कामोऽस्मि भरतर्षभ। कामोऽस्मि भरतर्षभ। बलं बलवतां चाहं कामरागविवर्जितम्। बलं बलवतां चाहं कामरागविवर्जितम्। धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। बलं बलवतां चाहं कामरागविवर्जितम्। धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। बलं बलवतां चाहं कामरागविवर्जितम्। धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावा। ये चैव सात्विका भावा। राजसास्तामसाश्च ये। राजसास्तामसाश्च ये। मत्त एवेति तान् विद्धि। मत्त एवेति तान् विद्धि। न त्वहं तेषु ते मयि। न त्वहं तेषु ते मयि। ये चैव सात्विका भावा राजसास्तामसाश्च ये। ये चैव सात्विका भावा राजसास्तामसाश्च ये। मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि। मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि। ये चैव सात्विका भावा राजसास्तामसाश्च ये। मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि। ये चैव सात्विका भावा राजसास्तामसाश्च ये। मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि। त्रिभिर्गुणमयैर्भावैः। त्रिभिर्गुणमयैर्भावैः। येभिः सर्वमिदं जगत्। येभिः सर्वमिदं जगत्। मोहितं नाभिजानाति। मोहितं नाभिजानाति। मामेभ्यः परमव्ययम्। मामेभ्यः परमव्ययम्। त्रिभिर्गुणमयैर्भावैरेभिः सर्वमिदं जगत्। त्रिभिर्गुणमयैर्भावैरेभिः सर्वमिदं जगत्। मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। त्रिभिर्गुणमयैर्भावैरेभिः सर्वमिदं जगत्। मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। त्रिभिर्गुणमयैर्भावैरेभिः सर्वमिदं जगत्। मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। दैवी ह्येषा गुणमयी। दैवी ह्येषा गुणमयी। मम माया दुरत्यया। मम माया दुरत्यया। मामेव ये प्रपद्यन्ते। मामेव ये प्रपद्यन्ते। मायामेतां तरन्ति ते। मायामेतां तरन्ति ते। दैवी ह्येषा गुणमयी मम माया दुरत्यया। दैवी ह्येषा गुणमयी मम माया दुरत्यया। मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते। मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते। दैवी ह्येषा गुणमयी मम माया दुरत्यया। मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते। दैवी ह्येषा गुणमयी मम माया दुरत्यया। मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते। न मां दुष्कृतिनो मूढाः। न मां दुष्कृतिनो मूढाः। प्रपद्यन्ते नराधमाः। प्रपद्यन्ते नराधमाः। माययापहृतज्ञाना। माययापहृतज्ञाना। आसुरं भावमाश्रिताः। आसुरं भावमाश्रिताः। न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः। न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः। माययापहृतज्ञाना आसुरं भावमाश्रिताः। माययापहृतज्ञाना आसुरं भावमाश्रिताः। न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः। माययापहृतज्ञाना आसुरं भावमाश्रिताः। न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः। माययापहृतज्ञाना आसुरं भावमाश्रिताः। चतुर्विधा भजन्ते माम्। चतुर्विधा भजन्ते माम्। जनाः सुकृतिनोऽर्जुन। जनाः सुकृतिनोऽर्जुन। आर्तो जिज्ञासुरर्थार्थी। आर्तो जिज्ञासुरर्थार्थी। ज्ञानी च भरतर्षभ। ज्ञानी च भरतर्षभ। चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन। चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन। आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन। आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन। आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञानी नित्ययुक्ता। तेषां ज्ञानी नित्ययुक्ता। एकभक्तिर्विशिष्यते। एकभक्तिर्विशिष्यते। प्रियो हि ज्ञानिनोत्यर्थम्। प्रियो हि ज्ञानिनोत्यर्थम्। अहं स च मम प्रियः। अहं स च मम प्रियः। तेषां ज्ञानी नित्ययुक्त एकभक्तिर्विशिष्यते। तेषां ज्ञानी नित्ययुक्त एकभक्तिर्विशिष्यते। प्रियो हि ज्ञानिनोत्यर्थमहं स च मम प्रियः। प्रियो हि ज्ञानिनोत्यर्थमहं स च मम प्रियः। तेषां ज्ञानी नित्ययुक्त एकभक्तिर्विशिष्यते। प्रियो हि ज्ञानिनोत्यर्थमहं स च मम प्रियः। तेषां ज्ञानी नित्ययुक्त एकभक्तिर्विशिष्यते। प्रियो हि ज्ञानिनोत्यर्थमहं स च मम प्रियः। उदाराः सर्व एवैते। उदाराः सर्व एवैते। ज्ञानी त्वात्मैव मे मतम्। ज्ञानी त्वात्मैव मे मतम्। आस्थितः स हि युक्तात्मा। आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम् मामेवानुत्तमां गतिम्। उदाराः सर्व एवैते ज्ञानी त्वात्वैव मे मतम्। उदाराः सर्व एवैते ज्ञानी त्वात्मैव मे मतम्। आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम्। आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम्। उदाराः सर्व एवैते ज्ञानी त्वात्मैव मे मतम्। आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम्। उदाराः सर्व एवैते ज्ञानी त्वात्मैव मे मतम्। आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम्। बहूनां जन्मनामन्ते बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते ज्ञानवान् मां प्रपद्यते। वासुदेवः सर्वमिति वासुदेवः सर्वमिति स महात्मा सुदुर्लभः स महात्मा सुदुर्लभः। बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते। वासुदेवः सर्वमिति स महात्मा सुदुर्लभः वासुदेवः सर्वमिति स महात्मा सुदुर्लभः। बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः। बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः। कामैस्तैस्तैर्हृतज्ञानाः कामैस्तैस्तैर्हृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः प्रपद्यन्तेऽन्यदेवताः। तं तन्नियममास्थाय तं तन्नियममास्थाय प्रकृत्या नियता स्वया प्रकृत्या नियता स्वया। कामैस्तैस्तैर्हृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः कामैस्तैस्तैर्हृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः। तं तन्नियममास्थाय प्रकृत्या नियता स्वया तं तन्नियममास्थाय प्रकृत्या नियता स्वया। कामैस्तैस्तैर्हृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः तं तन्नियममास्थाय प्रकृत्या नियता स्वया। कामैस्तैस्तैर्हृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः तं तन्नियममास्थाय प्रकृत्या नियता स्वया। यो यो यां यां तनुं भक्तः यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धाम् तस्य तस्याचलां श्रद्धां तामेव विदधाम्यहम् तामेव विदधाम्यहम्। यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति यो यो यायान्तनुम् भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलाम् श्रद्धाम् तामेव विदधाम्यहम्। तस्य तस्याचलाम् श्रद्धाम् तामेव विदधाम्यहम्। यो यो यायान्तनुम् भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलाम् श्रद्धाम् तामेव विदधाम्यहम्। यो यो यायान्तनुम् भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलाम् श्रद्धाम् तामेव विदधाम्यहम्। सतया श्रद्धया युक्तः। सतया श्रद्धया युक्तः। तस्याराधनमीहते। तस्याराधनमीहते। लभते च ततः कामान्। लभते च ततः कामान्। मय्यैव विहितान् हितान्। मय्यैव विहितान् हितान्। सतया श्रद्धया युक्तस्तस्याराधनमीहते। सतया श्रद्धया युक्तस्तस्याराधनमीहते। लभते च ततः कामान् मय्यैव विहितान् हितान्। लभते च ततः कामान् मय्यैव विहितान् हितान्। सतया श्रद्धया युक्तस्तस्याराधनमीहते। लभते च ततः कामान् मय्यैव विहितान् हितान्। सतया श्रद्धया युक्तस्तस्याराधनमीहते। लभते च ततः कामान् मय्यैव विहितान् हितान्। अन्तवत्तु फलं तेषाम्। अन्तवत्तु फलं तेषाम्। तद्भवत्यल्पमेधसाम्। तद्भवत्यल्पमेधसाम्। देवान् देवयजो यान्ति। देवान् देवयजो यान्ति। मद्भक्ता यान्ति मामपि। मद्भक्ता यान्ति मामपि। अन्तवत्तु फलं तेषाम् तद्भवत्यल्पमेधसाम्। अन्तवत्तु फलं तेषाम् तद्भवत्यल्पमेधसाम्। देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि। देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि। अन्तवत्तु फलं तेषाम् तद्भवत्यल्पमेधसाम्। देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि। अन्तवत्तु फलं तेषाम् तद्भवत्यल्पमेधसाम्। देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि। अव्यक्तं व्यक्तिमापन्नम्। अव्यक्तं व्यक्तिमापन्नम्। मन्यन्ते मामबुद्धयः। मन्यन्ते मामबुद्धयः। परं भावमजानन्तो। परं भावमजानन्तो। ममाव्ययमनुत्तमम्। ममाव्ययमनुत्तमम्। अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः। अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः। परं भावमजानन्तो ममाव्ययमनुत्तमम्। परं भावमजानन्तो ममाव्ययमनुत्तमम्। नाहं प्रकाशः सर्वस्य। नाहं प्रकाशः सर्वस्य। योगमाया समावृतः। योगमाया समावृतः। मूढोऽयं नाभिजानाति। मूढो यन्नाभिजानाति। लोको मामजमव्ययम्। लोको मामजमव्ययम्। नाहं प्रकाशः सर्वस्य योगमाया समावृतः। नाहं प्रकाशः सर्वस्य योगमाया समावृतः। मूढो यन्नाभिजानाति लोको मामजमव्ययम्। मूढो यन्नाभिजानाति लोको मामजमव्ययम्। नाहं प्रकाशः सर्वस्य योगमाया समावृतः। मूढो यन्नाभिजानाति लोको मामजमव्ययम्। नाहं प्रकाशः सर्वस्य योगमाया समावृतः। मूढो यन्नाभिजानाति लोको मामजमव्ययम्। वेदाहं समतीतानि। वेदाहं समतीतानि। वर्तमानानि चार्जुन। वर्तमानानि चार्जुन। भविष्याणि च भूतानि। भविष्याणि च भूतानि। मां तु वेद न कश्चन। मां तु वेद न कश्चन। वेदाहं समतीतानि वर्तमानानि चार्जुन। वेदाहं समतीतानि वर्तमानानि चार्जुन। भविष्याणि च भूतानि मां तु वेद न कश्चन। भविष्याणि च भूतानि मां तु वेद न कश्चन। वेदाहं समतीतानि वर्तमानानि चार्जुन। भविष्याणि च भूतानि मां तु वेद न कश्चन। वेदाहं समतीतानि वर्तमानानि चार्जुन। भविष्याणि च भूतानि मां तु वेद न कश्चन। इच्छाद्वेषसमुत्थेन। इच्छाद्वेषसमुत्थेन। द्वन्द्वमोहेन भारत। द्वन्द्वमोहेन भारत। सर्वभूतानि सम्मोहम्। सर्वभूतानि सम्मोहम्। सर्गे यान्ति परन्तप। सर्गे यान्ति परन्तप। इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत। इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत। सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप। सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप। इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत। सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप। इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत। सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप। येषां त्वन्तगतं पापम्। येषां त्वन्तगतं पापम्। जनानां पुण्यकर्मणाम्। जनानां पुण्यकर्मणाम्। ते द्वन्द्वमोहनिर्मुक्ता। ते द्वन्द्वमोहनिर्मुक्ता। भजन्ते मां दृढव्रताः। भजन्ते मां दृढव्रताः। येषां त्वन्तगतं पापं जनानां पुण्यकर्मणाम्। येषां त्वन्तगतं पापं जनानां पुण्यकर्मणाम्। ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः। ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः। येषां त्वन्तगतं पापं जनानां पुण्यकर्मणाम्। ते द्वन्द्वमोहनिर्मुक्ता। भक्ता भजन्ते मां दृढव्रताः। येषाम् त्वन्तगतम् पापम् जनानाम् पुण्यकर्मणाम् ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः। जरामरणमोक्षाय जरामरणमोक्षाय मामाश्रित्य यतन्ति ये मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलम् अध्यात्मं कर्म चाखिलम्। जरामरणमोक्षाय मामाश्रित्य यतन्ति ये जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नमध्यात्मं कर्म चाखिलम् ते ब्रह्म तद्विदुः कृत्स्नमध्यात्मं कर्म चाखिलम्। जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नमध्यात्मं कर्म चाखिलम्। जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नमध्यात्मं कर्म चाखिलम्। साधिभूताधिदैवं माम् साधिभूताधिदैवं माम् साधियज्ञं च ये विदुः साधियज्ञं च ये विदुः प्रयाणकालेऽपि च माम् प्रयाणकालेऽपि च माम् ते विधुर्युक्तचेतसः ते विदुर्युक्तचेतसः। साधिभूताधिदैवं मां साधियज्ञं च ये विदुः साधिभूताधिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विधुर्युक्तचेतसः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः। साधिभूताधिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विधुर्युक्तचेतसः। साधिभूताधिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः।